सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यामासीत् अन्तरिक्षम् श्रीविष्णोऽद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाह भेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु काले सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनयदास्ते ध्याता पुरस्ताद्यमुदा जहार शक्तः स विद्वान् प्रतिशश्रतस्रः तमेवं विद्वानमत इह भवति नान्यः पन्थाप्यथाय विद्यते ॐ तेन यज्ञवयजन्तु देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते तत्र पूर्वे साध्याः सन्ति